इखेत्वोर्जेत्वाभ्यायवस्थदेवो वः सविता प्रार्पयतु श्रेष्ठतमा यकर्मण आप्यायध्वमग्न्या इन्द्राय भागं प्रजावतीरनमीवा अयक्ष्मामा वस्तेन ईशतमाभशग्गो सोऽध्रुवा अस्मिन् गोपतौ स्यात् बभीर्जजमा तस्य पशून् पाहि वसोः पवित्रमसिद्यौरसि पृथिव्यसि मातरिश्वनो घर्मोऽसि विश्वधाऽसि परमेण धाम्ना दृग्गो हस्वमाद्भर्माते यज्ञपतिर्भारिकीत वसोः पवित्रमसि शतधारं वसोः पवित्रमसि सहस्रधारम् देवस्त्वा सविता पुनातु वसोः पवित्रेण शतधारे न सुप्वा कामदुक्षाः सा विश्वायुः सा विश्वकर्मा सा विश्वधाराः इन्द्रस्य त्वा भागगो सोमेन तलक्ष्मी विष्णो हव्यगो रक्ष अग्निव्रतमते व्रतं च रक्षामि तच्छकेयं तन्मे राज्यताम् इदमहमनृतात् सत्यमुपैमि कस्त्वाजुनक्ति सत्त्वाजुनक्ति कस्मै त्वाजुनक्ति तस्मै त्वाजुनक्ति कर्मणे वां वेखाय वाम् प्रत्युष्टगो रक्षाः प्रत्युष्टा अरातयो निष्टप्तगो रक्षो निष्टप्ता अरातयः उर्वन्तरिक्षमन्वेमि धूरसि धूर्वधूर्वन्तं धूर्वतं जोष्मान् धूर्वतितं धूर्वजं वयन् धूर्वामः देवानामसि बह्नितमग्गो सस्नितमं पक्रितमं दुष्टतमं देवहूतमम् अर्हुतमसि हविर्धानं दृग्गो हस्वमाभर्माते यज्ञपतिर्भारिखीत विष्णुस्त्वाक्रमतामुर्वातायापहतग्गो रक्षो यच्छन्तां पञ्च देवस्य त्वा सवितुः प्रसवेश्विनोर्बाहुभ्यां पूष्णो हस्ताभ्याम् अग्नये जुष्टं गृह्णाम्यग्निहोमाभ्यां जुष्टं गृह्णामि
भूतायत्वा नारातयेश्वरभिरिखे खन्द्रिगुहन्तान् दुर्जाः पृथिव्यामुर्ध्वन्तरिक्षमन्वेमि पृथिव्यास्त्वा नाभौ साधयाम्यदित्या उपस्थेऽग्ने हव्यग्गो रक्ष पवित्रे स्थो वैष्णव्यौ सवितुर्वाः प्रसव उत्कुनाम्यच्छिद्रे न पवित्रे न सूर्यस्य रश्मिभिः देवीरापो अग्रे गुवो अग्रे पूवोग्र इममद्य जज्ञन्नयताग्रे जज्ञपतिगु सुधातुञ्जज्ञपतिन्दे वयुवम् जुग्मा इन्द्रो वृणीत वृत्रतूर्जे जूयमिन्द्रमवृणीध्वं वृत्रतूर्जे प्रोक्षितास्थ अग्नये त्वा दुष्टं प्रोक्षाम्यग्निहोमाभ्यां त्वा दुष्टं प्रोक्षामि दैव्याय कर्मणेषु दद्वन्देव यज्ञायै दद्वो शुद्धाः परा जग्नुरिदं वस्तच्छुन्धामि शर्मास्य वधूतगो रक्षो वधूता अरातयो दित्यास्त्वगसि प्रतित्वादितिर्वेषु अद्रिरसिद्वानस्पत्यो ग्रावासि प्रेतो बुध्नाः प्रतित्वा दित्यास्त्वग्वेत्तु अग्नेस्तनूरसिद्वाचो विसर्जनं देववीतये त्वा गृह्णामि बृहद्ग्रावासिद्वानस्पत्याः स इदं देवेभ्यो हविः शमीक्व सुशमि शमीक्व हविक्रेदेहि हविक्रेदेहि कुक्कुटोऽसि मधुर्भ इखमूर्जमावदत्वयाभ्वयग्गु सङ्घातग्गु सङ्घातञ्जेक्मव्वरेखवृद्धमसि प्रतित्वाभ्वरेखवृद्धं वेत्तु परा पूतग्गु रक्षाः परा पूता अरातयो तहतग्गु रक्षो वायुर्वोग्विविनक्तु देवो वः सविता हिरण्यपानिः प्रतिगृह्णात्वच्छिद्रे न पानिना दृष्टिरस्य पाग्ने अग्निमामादञ्जहिनिक्रव्यादग्गु सेधा देव यजम्बः ध्रुवमसि पृथिवीन्द्रिग्गो ब्रह्मवनित्वा क्षत्रवनि सजा तवन्युपदधामि भ्रातृव्यस्य वधाय अग्ने ब्रह्म गृह्णीग्वधरुणमस्यन्तरिक्षन्द्रिग्गो अब्रह्मवनित्वा क्षत्रवनि सजा तवन्युपदधामि भ्रातृव्यस्य वधाय धर्त्रमसि दिवन्द्रिग्गो ब्रह्मवनित्वा क्षत्रवनि सजा तवन्युपदधामि भ्रातृव्यस्य वधाय विश्वाभ्यस्त्वाशाभ्य उपदधामि जितस्थोर्ध्वजितो भृगूना मङ्गिरसान्तपसा सप्यध्वम् शर्मास्य वधूतग्गो रक्षो वधूता अरातयो दित्यास्त्वगसि प्रतित्वादितिर्वेत्तु दिघनासि पर्वती प्रतित्वादित्यास्त्वग्वेत्तु दिवस्कम्भनीरसि दिघना सी पार्वतेयि प्रतित्वा पर्वती वेत्तु धान्यमसि धिनुहि देवान् प्राणायत्वो दानायत्वा व्यानायत्वा दीर्घामनुप्रसिद्धिमायुखे धान् देवो वः सविता हिरण्यपानिः प्रतिगृह्णात्वच्छिद्रे न पानिना चक्षुषे त्वा महीनां पयोषि देवस्य त्वा सवितुः प्रसवेश्विनोर्बाहुभ्यां पूष्णो हस्ताभ्यां संवपामि समाप ओखधीभिः समोखधयोरसेन सद्गोरेवतीर्जगतीभिः पृच्छन्ताग्गुसं मधुमतिर्मधुमतीभिः पृच्छन्ताम् जनयत्यैत्वा सञ्जौमीदमग्नेरिदमग्निहोमयो रिखेत्वा घर्मोऽसि विश्वायुरुर्प्रथा उर्प्रतस्वो ऋते यज्ञपतिः प्रथता मग्निष्टे त्वचं माहिगुषि देवस्त्वा सविताश्रपयतु वरेकिष्टे धिनाके माभिर्मा संविक्था अतमेरुर्जज्ञोतमेरुर्जजमानस्य प्रजा भूयात्रिताय त्वा द्विताय त्वैकताय त्वा
देवस्य त्वा सवितुः प्रसवेष्विनोर्बाहुभ्याम् उष्णो हस्ताभ्याम् आददेध्वरप्रेतं देवेभ्य इन्द्रस्य बाहुरसि दक्षिणाः सहस्रवृष्टिः शततेजा वायुरसि दिग्मतेजाद्विखतो बधाः पृथिवी देवयजन्यो खद्यास्ते नूनं माहिगो शिखं व्रजं गच्छ गोष्ठानं वरेखतु तेजौर्बधानदे वसविताः परमस्यां पृथिव्याकुशते न पाशैर्जोऽस्मान् द्वेष्टिजं विघ्मस्तमतो मामौक अपाररुं पृथिव्यै देवयोजनाद्वध्यासं व्रजं गच्छ गोष्ठानं वरेखतु तेजौ बधान देव सविताः परमस्यां पृथिव्याकुशते न पाशैर्जोऽस्मान् द्वेष्टिजं च भजन् विघ्मस्तमतो मामौक अररो दिवं मा भक्तो द्रप्सस्तेज्यां मास्कन् व्रजं गच्छ गोष्ठानं वरेखतु तेज्यौ बधान देव सविताः परमस्यां पृथिव्याकुशते न पाशैर्जोऽस्मान् द्वेष्टिजं च भजन् विघ्मस्तमतो मामौक गायत्रेण त्वाच्छन्दसा परिगृह्णामि त्रैस्तुवेन त्वाच्छन्दसा परिगृह्णामि जागतेन त्वाच्छन्दसा परिगृह्णामि सूक्ष्मा चासि शिवा चासि स्योना चासि सुखदा चास्यूर्जस्वती चासि पयस्वती च पुरा क्रूरस्य विश्रेको विरक्षिन्नुदादाय पृथिवीं जीवदानुम् जामैरयंश्चन्द्रमसि स्वधा विस्तामुधीरासो अनुदिश्य जजन्ते प्रोक्षणीरासादयद्विखतो बधोऽसि प्रत्युष्टगो रक्षाः प्रत्युष्टा अरातयो निष्टप्तगो रक्षो निष्टप्ता अरातयः अनिशितोऽसि सपत्नक्षिद्वाजिनन्त्वा वाजेध्याये सम्माग्मि प्रत्युष्टगो रक्षाः प्रत्युष्टा अरातयो निष्टप्तगो रक्षो निष्टप्ता अरातयः अनिशितासि सपत्नक्षिद्वाजिनीन्त्वा वाजेध्याये सम्माग्मि अदित्यैरास्नासि विष्णोर्वेक्पो स्यूर्जे त्वा दब्धेन त्वा चक्षुखावो पश्यामि अग्नेर्जिह्वासि सुहृद्देवेभ्यो धाम्ने धाम्ने मे भव जजुखे यजुखे सवितुस्त्वा प्रसव उत्तोनाम्यच्छिद्रेण पवित्रेण सूर्यस्य रश्मिभिः सवितुर्वाः प्रसव उत्तोनाम्यच्छिद्रेण पवित्रेण सूर्यस्य रश्मिभिः तेजोऽसि शुक्रमस्य मृतमसि धामनामा सुप्रियं देवानामनारिष्टं देवयजनमसि हरिः ॐ कृष्णोऽस्याखरेष्ठो